नहीं आएगी नर्मदा तो तू महारानी। भी आ जाएगा। आ जाए। हाँ, इधर आ जा बेटा, यहाँ बैठ। नर्मदाष्टक कर लेते हैं और आरती। सिन्धु सिन्धु शुष्कल तरंग भंग रंजितं दिशस्सु पाप जात जात कारी वारि संयुतं कृतांत दूत कालभूत भीतिहारि वर्मदे त्वदीय पाद पंकजं नमामि देवि नर्मदे त्वदीय देवी नर्मदे नमामि देवि नर्मदे त्वदीय पाद पंकजं नमामि देवि नर्मदे त्वदम्बुलीन दीनमीन दिव्य संप्रदायकं कलोमलोघभारहारि सर्वतीर्थनायकं सुमत्स नक्र चक्र चक्रवाक शर्मदे त्वदीय पाद पंकजं नमामि देवि नर्मदे नमामि देवि।